ओं सुब्रह्मण्य अष्टोत्तरशतनामावली। ओं स्कन्दाय नमः। ओं गुहाय नमः। ओं षण्मुखाय नमः। ओं पालनेत्रसुताय नमः। ओं प्रभवे नमः। ओं पिङ्गलाय नमः। ओं कृत्तिकासूनवे नमः। ओं शिखिवाहाय नमः। ओं द्विषड्भुजाय नमः। ओं द्विषन्नेत्राय नमः। ओं शक्तिधराय नमः। ओं पिशितासप्रभञ्जनाय नमः। ओं तारकासुरसंहर्त्रे नमः। ओं रक्षोबलविमर्दनाय नमः। ओं मत्ताय नमः। ओं प्रमत्ताय नमः। ओं उन्मत्ताय नमः। ओं सुरसैन्यसुररक्षकाय नमः। ओं देवसेनापतये नमः। ओं प्राज्ञाय नमः। ओं कृपालवे नमः। ओं भक्तवत्सलाय नमः। ओं उमासुताय नमः। ओं शक्तिधराय नमः। ओं कुमाराय नमः। ओं क्रौञ्चदारणाय नमः। ओं सेनान्ये नमः। ओं अग्निजन्मने नमः। ओं विशाखाय नमः। ओं शङ्करात्मजाय नमः। ओं शिवस्वामिने नमः। ओं गुणस्वामिने नमः। ओं सर्वस्वामिने नमः। ओं सनातनाय नमः। ओं अनन्तशक्तये नमः। ओं अक्षोभ्याय नमः। ओं पार्वतीप्रियनन्दनाय नमः। ओं गङ्गासुताय नमः। ओं शरोद्भूताय नमः। ओं आहुताय नमः। ओं पावकात्मजाय नमः। ओं जृम्भाय नमः। ओं प्रजृम्भाय नमः। ओं उज्जृम्भाय नमः। ओं कमलासनसंस्थिताय नमः। ओं एकवर्णाय नमः। ओं द्विवर्णाय नमः। ओं त्रिवर्णाय नमः। ओं सुमनोहराय नमः। ओं चतुर्वर्णाय नमः। ओं पञ्चवर्णाय नमः। ओं प्रजापतये नमः। ओं अहम्पतये नमः। ओं अग्निगर्भाय नमः। ओं समीगर्भाय नमः। ओं विश्वरेतसे नमः। ओं सुरारिघ्ने नमः। ओं हरिद्वर्णाय नमः। ओं शुभकराय नमः। ओं वटवे नमः। ओं वटुवेषभृते नमः। ओं पूष्णे नमः। ओं गभस्तये नमः। ओं गहनाय नमः। ओं चन्द्रवर्णाय नमः। ओं कलाधराय नमः। ओं मायाधराय नमः। ओं महामायिने नमः। ओं कैवल्याय नमः। ओं शङ्करात्मजाय नमः। ओं विश्वयोनये नमः। ओं अमेकात्मये नमः। ओं तेजोनिधये नमः। ओं अनामयाय नमः। ओं परमेष्ठिने नमः। ओं परब्रह्मणे नमः। ओं वेदगर्भाय नमः। ओं विरुत्सुताय नमः। ओं पुलन्दकन्याभर्त्रे नमः। ओं महासारस्वताहृताय नमः। ओं आश्रिताखिलदात्रे नमः। ओं चौरज्ञाय नमः। ओं रोगनाशनाय नमः। ओं अनन्तमूर्तये नमः। ओं आनन्दाय नमः। ओं शिखण्डीकृतकेतनाय नमः। ओं डम्भाय नमः। ओं परमडम्भाय नमः। ओं महाडम्भाय नमः। ओं वृषाकपये नमः। ओं कारणोपात्तदेहाय नमः। ओं कारणातीतविग्रहाय नमः। ओं अनीश्वराय नमः। ओं अमृताय नमः। ओं प्राणाय नमः। ओं प्राणायामपरायणाय नमः। ओं विरुद्धहन्त्रे नमः। ओं वीरज्ञाय नमः। ओं रक्तास्याय नमः। ओं श्यामकन्धराय नमः। ओं सुब्रह्मण्याय नमः। ओं गुहाय नमः। ओं प्रीताय नमः। ओं ब्राह्मणाय नमः। ओं ब्राह्मणप्रियाय नमः। ओं वेदवेद्याय नमः। ओं अक्षयफलदाय नमः। ओं वल्लीदेवसेनासमेत श्री सुब्रह्मण्यस्वामिने नमः। इति श्री सुब्रह्मण्य अष्टोत्तरशतनामावली। Please subscribe.